रजस्याय च नमः सुप्याय च हरित्याय च नमः लोप्याय च चौलप्याय च नमः उर्म्याय च नमः सुर्म्याय च पर्णाय च पर्णशद्याय च अपगुणाय च अभिज्ञते च अक्यदते च प्रक्यदते च किरकेभ्यो देवनागरुदेभ्यो विक्षणकेभ्यो विक्षणोत्केभ्यो मे रहस्यदेभ्यो अमित्केभ्यो द्रापि निद्रा अन्धे सरस्वती दरिद्र निर्वहितं येषां पुरुषनामा मेष पशुनामा वीरमो येषां किंचनामत याति रुद्रशिवा तनु शिवा विश्वाः भेषजे शिवरुद्रस्य भेषजी तया नो मृड जीवसे इमागो रुद्राय तपसे कपर्दिने क्षयदुराय प्रवरामहेमितं यतानः चमस्पदे चतुष्पदे विश्वं पुष्पं ग्रामे अस्मिन् अनातुरं रोडनो रुद्रो तनो मयस्कृति क्षयदुराय नमसा विधेत्तदे यच्चञ्च योच्च मनुराय जेपित तदस्यावा तव रुद्रो प्रणीतो महन्तमतनु अर्पत्यमातो पितरं मोदमातरं प्रियनो मानस्तोक्य रुद्रऋष मानस्तोक्य तनये